बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः वस्य सः प्रवस्य सो विवाहं विवाहं वस्य सः प्रवस्य सो विवाहं विवाहं वस्य सो विवाहमाप्नोत्याप्नोति विवाहं वस्य सो विवाहमाप्नोति आप्नोति विवाहं विवाहमाप्नोति यो य आप्नोति विवाहं विवाहमाप्नोति यः आप्नोति यो य आप्नोत्याप्नोति य एवमेव याप्नोत्याप्नोति य एवमेव यो य एवं वेद वेदैवं यो य एवं वेद वेदैवमेवं वेद